श्रीशिवेन कृतं विष्णुस्तोत्रम्। हर उवाच। नमस्ते देवतानाथ नमस्ते गरुडध्वज शङ्खचक्रगदापाणे वासुदेव नमोऽस्तु ते। नमस्ते निर्गुणानन्त अप्रतर्क्याय वेधसे ज्ञानाज्ञाननिरालम्ब सर्वालम्ब नमोऽस्तु ते। रजोयुक्त नमस्तेस्तु ब्रह्ममूर्ते सनातन त्वया सर्वमिदं नाथ जगत्सृष्टं चराचरं। सर्वाधिष्ठितलोकेश विष्णुमूर्ते अधोक्षज प्रजापाल महाबाहो जनार्दन नमोऽस्तु ते। तमोमूर्ते अहं येष त्वदंस क्रोधसम्भव गुणाभियुक्तदेवेश सर्वव्यापिन्नमोऽस्तु ते। भूरियं त्वं जगन्नाथ जलाम्बरहुतासनः वायुर्बुद्धिर्मनश्चापि शर्वरी त्वं नमोऽस्तु ते। धर्मो यज्ञस्तपः सत्य महिंसा शौचमार्जवं क्षमादानं दया लक्ष्मीर्ब्रह्मचर्यं त्वमीश्वर। त्वं साङ्गाश्चतुरो वेदास्त्वं वेद्यो वेदपारगः उपवेदा भवानी स सर्वोऽसि त्वं नमोऽस्तु ते। नमो नमस्ते च्युतचक्रपाणे नमोऽस्तु ते माधवमीनमूर्ते। लोके भवान् कारुणिको मतो मे त्रायस्व मां केशवपापबन्धनात्। ममाशुभं नाशय विग्रहस्तं यद्ब्रह्महत्याभिभवं बभूव। दग्धोऽस्मि नष्टोऽस्मि समेक्षकारी पुनीहि तीर्थोऽसि नमो नमस्ते। नमस्ते देवतानाथ नमस्ते गरुडध्वज शङ्खचक्रगदापाणे वासुदेव नमोऽस्तु ते। नमस्ते निर्गुणानन्त अप्रतर्क्याय वेधसे ज्ञानाज्ञाननिरालम्ब सर्वालम्ब नमोऽस्तु ते। रजोयुक्त नमस्तेस्तु ब्रह्ममूर्ते सनातन त्वया सर्वमिदं नाथ जगत्सृष्टं चराचरं। सर्वाधिष्ठितलोकेश विष्णुमूर्ते अधोक्षज प्रजापाल महाबाहो जनार्दन नमोऽस्तु ते। तमोमूर्ते अहं येष त्वदंस क्रोधसम्भव गुणाभियुक्तदेवेश सर्वव्यापिन्नमोऽस्तु ते। भूरियं त्वं जगन्नाथ जलाम्बरहुतासनः वायुर्बुद्धिर्मनश्चापि शर्वरी त्वं नमोऽस्तु ते। धर्मो यज्ञस्तपः सत्य महिंसा शौचमार्जवं क्षमादानं दया लक्ष्मीर्ब्रह्मचर्यं त्वमीश्वर। त्वं साङ्गाश्चतुरो वेदास्त्वं वेद्यो वेदपारगः उपवेदा भवानी स सर्वोऽसि त्वं नमोऽस्तु ते। नमो नमस्ते च्युतचक्रपाणे नमोऽस्तु ते माधवमीनमूर्ते। लोके भवान् कारुणिको मतो मे त्रायस्व मां केशवपापबन्धनात्। ममाशुभं नाशय विग्रहस्तं यद्ब्रह्महत्याभिभवं बभूव। दग्धोऽस्मि नष्टोऽस्मि समेक्षकारी पुनीहि तीर्थोऽसि नमो नमस्ते। नमस्ते देवतानाथ नमस्ते गरुडध्वज शङ्खचक्रगदापाणे वासुदेव नमोऽस्तु ते। नमस्ते निर्गुणानन्त अप्रतर्क्याय वेधसे ज्ञानाज्ञाननिरालम्ब सर्वालम्ब नमोऽस्तु ते। रजोयुक्त नमस्तेस्तु ब्रह्ममूर्ते सनातन त्वया सर्वमिदं नाथ जगत्सृष्टं चराचरं। सर्वाधिष्ठितलोकेश विष्णुमूर्ते अधोक्षज प्रजापाल महाबाहो जनार्दन नमोऽस्तु ते। तमोमूर्ते अहं येष त्वदंस क्रोधसम्भव गुणाभियुक्तदेवेश सर्वव्यापिन्नमोऽस्तु ते। भूरियं त्वं जगन्नाथ। जलाम्बरहुतासनः। वायुर्बुद्धिर्मनश्चापि शर्वरी त्वं नमोऽस्तु ते। धर्मो यज्ञस्तपः सत्य महिंसा शौचमार्जवं क्षमादानं दया लक्ष्मीर्ब्रह्मचर्यं त्वमीश्वर। त्वं साङ्गाश्चतुरो वेदास्त्वं वेद्यो वेदपारगः। उपवेदा भवानी स सर्वोऽसि त्वं नमोऽस्तु ते। नमो नमस्ते च्युतचक्रपाणे नमोऽस्तु ते माधव मीनमूर्ते। लोके भवान् कारुणिको मतो मे त्रायस्व मां केशव पापबन्धनात्। ममाशुभं नाशय विग्रहस्तं यद्ब्रह्महत्याभिभवं बभूव। दग्धोऽस्मि नष्टोऽस्मि समेक्षकारी पुनीहि तीर्थोऽसि नमो नमस्ते। नमस्ते देवतानाथ नमस्ते गरुडध्वज शङ्खचक्रगदापाणे वासुदेव नमोऽस्तु ते। नमस्ते निर्गुणानन्त अप्रतर्क्याय वेधसे ज्ञानाज्ञाननिरालम्ब सर्वालम्ब नमोऽस्तु ते। रजोयुक्त नमस्तेस्तु ब्रह्ममूर्ते सनातन त्वया सर्वमिदं नाथ जगत्सृष्टं चराचरं। सर्वाधिष्ठितलोकेश विष्णुमूर्ते अधोक्षज प्रजापाल महाबाहो जनार्दन नमोऽस्तु ते। तमोमूर्ते अहं येष त्वदंस क्रोधसम्भव गुणाभियुक्तदेवेश सर्वव्यापिन्नमोऽस्तु ते। भूरियं त्वं जगन्नाथ जलाम्बरहुतासनः वायुर्बुद्धिर्मनश्चापि शर्वरी त्वं नमोऽस्तु ते। धर्मो यज्ञस्तपः सत्य महिंसा शौचमार्जवं क्षमादानं दया लक्ष्मीर्ब्रह्मचर्यं त्वमीश्वर। त्वं साङ्गाश्चतुरो वेदास्त्वं वेद्यो वेदपारगः। उपवेदा भवानी स सर्वोऽसि त्वं नमोऽस्तु ते। नमो नमस्ते च्युतचक्रपाणे नमोऽस्तु ते माधव मीनमूर्ते। लोके भवान् कारुणिको मतो मे त्रायस्व मां केशव पापबन्धनात्। ममाशुभं नाशय विग्रहस्तं यद्ब्रह्महत्याभिभवं बभूव। दग्धोऽस्मि नष्टोऽस्मि समेक्षकारी पुनीहि तीर्थोऽसि नमो नमस्ते। नमस्ते देवतानाथ नमस्ते गरुडध्वज शङ्खचक्रगदापाणे वासुदेव नमोऽस्तु ते। नमस्ते निर्गुणानन्त अप्रतर्क्याय वेधसे ज्ञानाज्ञाननिरालम्ब सर्वालम्ब नमोऽस्तु ते। रजोयुक्त नमस्तेस्तु ब्रह्ममूर्ते सनातन त्वया सर्वमिदं नाथ जगत्सृष्टं चराचरं। सर्वाधिष्ठितलोकेश विष्णुमूर्ते अधोक्षज प्रजापाल महाबाहो जनार्दन नमोऽस्तु ते। तमोमूर्ते अहं येष त्वदंस क्रोधसम्भव गुणाभियुक्तदेवेश सर्वव्यापिन्नमोऽस्तु ते। भूरियं त्वं जगन्नाथ जलाम्बरहुतासनः वायुर्बुद्धिर्मनश्चापि शर्वरी त्वं नमोऽस्तु ते। धर्मो यज्ञस्तपः सत्य महिंसा शौचमार्जवं क्षमादानं दया लक्ष्मीर्ब्रह्मचर्यं त्वमीश्वर। त्वं साङ्गाश्चतुरो वेदास्त्वं वेद्यो वेदपारगः। उपवेदा भवानी स सर्वोऽसि त्वं नमोऽस्तु ते। नमो नमस्ते च्युतचक्रपाणे नमोऽस्तु ते माधव मीनमूर्ते। लोके भवान् कारुणिको मतो मे त्रायस्व मां केशव पापबन्धनात्। ममाशुभं नाशय विग्रहस्तं यद्ब्रह्महत्याभिभवं बभूव। दग्धोऽस्मि नष्टोऽस्मि समेक्षकारी पुनीहि तीर्थोऽसि नमो नमस्ते। नमस्ते देवतानाथ नमस्ते गरुडध्वज शङ्खचक्रगदापाणे वासुदेव नमोऽस्तु ते। नमस्ते निर्गुणानन्त अप्रतर्क्याय वेधसे ज्ञानाज्ञाननिरालम्ब सर्वालम्ब नमोऽस्तु ते। रजोयुक्त नमस्तेस्तु ब्रह्ममूर्ते सनातन त्वया सर्वमिदं नाथ जगत्सृष्टं चराचरं। सर्वाधिष्ठितलोकेश विष्णुमूर्ते अधोक्षज प्रजापाल महाबाहो जनार्दन नमोऽस्तु ते। तमोमूर्ते अहं येष त्वदंस क्रोधसम्भव गुणाभियुक्त देवेश सर्वव्यापिन्नमोऽस्तु ते। भूरियं त्वं जगन्नाथ जलाम्बरहुतासनः वायुर्बुद्धिर्मनश्चापि शर्वरी त्वं नमोऽस्तु ते। धर्मो यज्ञस्तप सत्य महिंसा शौचमार्जवं क्षमादानं दया लक्ष्मीर्ब्रह्मचर्यं त्वमीश्वर। त्वं साङ्गाश्चतुरो वेदास्त्वं वेद्यो वेदपारगः उपवेदा भवानी स सर्वोऽसि त्वं नमोऽस्तु ते। नमो नमस्ते च्युतचक्रपाणे नमोऽस्तु ते माधवमीनमूर्ते। लोके भवान् कारुणिको मतो मे त्रायस्व मां केशवपापबन्धनात्। ममाशुभं नाशय विग्रहस्तं यद्ब्रह्महत्याभिभवं बभूव। दग्धोऽस्मि नष्टोऽस्मि समेक्षकारी पुनीहि तीर्थोऽसि नमो नमस्ते। नमस्ते देवतानाथ नमस्ते गरुडध्वज शङ्खचक्रगदापाणे वासुदेव नमोऽस्तु ते। नमस्ते निर्गुणानन्त अप्रतर्क्याय वेधसे ज्ञानाज्ञाननिरालम्ब सर्वालम्ब नमोऽस्तु ते। रजोयुक्त नमस्तेस्तु ब्रह्ममूर्ते सनातन त्वया सर्वमिदं नाथ जगत्सृष्टं चराचरं। सर्वाधिष्ठितलोकेश विष्णुमूर्ते अधोक्षज प्रजापाल महाबाहो जनार्दन नमोऽस्तु ते। तमोमूर्ते अहं येष त्वदंस क्रोधसम्भव गुणाभियुक्त देवेश सर्वव्यापिन्नमोऽस्तु ते। भूरियं त्वं जगन्नाथ जलाम्बरहुतासनः वायुर्बुद्धिर्मनश्चापि शर्वरी त्वं नमोऽस्तु ते। धर्मो यज्ञस्तप सत्य महिंसा शौचमार्जवं क्षमादानं दया लक्ष्मीर्ब्रह्मचर्यं त्वमीश्वर। त्वं साङ्गाश्चतुरो वेदास्त्वं वेद्यो वेदपारगः उपवेदा भवानी स सर्वोऽसि त्वं नमोऽस्तु ते। नमो नमस्ते च्युतचक्रपाणे नमोऽस्तु ते माधवमीनमूर्ते। लोके भवान् कारुणिको मतो मे त्रायस्व मां केशवपापबन्धनात्। ममाशुभं नाशय विग्रहस्तं यद्ब्रह्महत्याभिभवं बभूव। दग्धोऽस्मि नष्टोऽस्मि समेक्षकारी पुनीहि तीर्थोऽसि नमो नमस्ते। नमस्ते देवतानाथ नमस्ते गरुडध्वज शङ्खचक्रगदापाणे वासुदेव नमोऽस्तु ते। नमस्ते निर्गुणानन्त अप्रतर्क्याय वेधसे ज्ञानाज्ञाननिरालम्ब सर्वालम्ब नमोऽस्तु ते। रजोयुक्त नमस्तेस्तु ब्रह्ममूर्ते सनातन त्वया सर्वमिदं नाथ जगत्सृष्टं चराचरं। सर्वाधिष्ठितलोकेश विष्णुमूर्ते अधोक्षज प्रजापाल महाबाहो जनार्दन नमोऽस्तु ते। तमोमूर्ते अहं येष त्वदंस क्रोधसम्भव गुणाभियुक्त देवेश सर्वव्यापिन्नमोऽस्तु ते। भूरियं त्वं जगन्नाथ जलाम्बरहुतासनः वायुर्बुद्धिर्मनश्चापि शर्वरी त्वं नमोऽस्तु ते। धर्मो यज्ञस्तप सत्य महिंसा शौचमार्जवं क्षमादानं दया लक्ष्मीर्ब्रह्मचर्यं त्वमीश्वर। त्वं साङ्गाश्चतुरो वेदास्त्वं वेद्यो वेदपारगः। उपवेदा भवानी स सर्वोऽसि त्वं नमोऽस्तु ते। नमो नमस्ते च्युतचक्रपाणे नमोऽस्तु ते माधवमीनमूर्ते। लोके भवान् कारुणिको मतो मे त्रायस्व मां केशवपापबन्धनात्। ममाशुभं नाशय विग्रहस्तं यद्ब्रह्महत्याभिभवं बभूव। दग्धोऽस्मि नष्टोऽस्मि समेक्षकारी पुनीहि तीर्थोऽसि नमो नमस्ते। नमस्ते देवतानाथ नमस्ते गरुडध्वज शङ्खचक्रगदापाणे वासुदेव नमोऽस्तु ते। नमस्ते निर्गुणानन्त अप्रतर्क्याय वेधसे ज्ञानाज्ञाननिरालम्ब सर्वालम्ब नमोऽस्तु ते। रजोयुक्त नमस्तेऽस्तु ब्रह्ममूर्ते सनातन त्वया सर्वमिदं नाथ जगत्सृष्टं चराचरं। सर्वाधिष्ठितलोकेश विष्णुमूर्ते अधोक्षज प्रजापालमहाबाहो जनार्दन नमोऽस्तु ते। तमोमूर्ते अहं येष त्वदंस क्रोधसम्भव गुणाभियुक्तदेवेश सर्वव्यापिन्नमोऽस्तु ते। भूरियं त्वं जगन्नाथ जलाम्बरहुतासनः वायुर्बुद्धिर्मनश्चापि शर्वरी त्वं नमोऽस्तु ते। धर्मो यज्ञस्तपः सत्यमहिंसा शौचमार्जवं क्षमादानं दया लक्ष्मीर्ब्रह्मचर्यं त्वमीश्वर। त्वं साङ्गाश्चतुरो वेदास्त्वं वेद्यो वेदपारगः। उपवेदा भवानी स सर्वोऽसि त्वं नमोऽस्तु ते। नमो नमस्ते च्युतचक्रपाणे नमोऽस्तु ते माधवमीनमूर्ते। लोके भवान् कारुणिको मतो मे त्रायस्व मां केशवपापबन्धनात्। ममाशुभं नाशय विग्रहस्तं यद्ब्रह्महत्याभिभवं बभूव। दग्धोऽस्मि नष्टोऽस्मि समेक्षकारी पुनीहि तीर्थोऽसि नमो नमस्ते। नमस्ते देवतानाथ नमस्ते गरुडध्वज शङ्खचक्रगदापाणे वासुदेव नमोऽस्तु ते। नमस्ते निर्गुणानन्त अप्रतर्क्याय वेधसे ज्ञानाज्ञाननिरालम्ब सर्वालम्ब नमोऽस्तु ते। रजोयुक्त नमस्तेऽस्तु ब्रह्ममूर्ते सनातन त्वया सर्वमिदं नाथ जगत्सृष्टं चराचरं। सर्वाधिष्ठितलोकेश विष्णुमूर्ते अधोक्षज प्रजापालमहाबाहो जनार्दन नमोऽस्तु ते। तमोमूर्ते अहं येष त्वदंस क्रोधसम्भव गुणाभियुक्तदेवेश सर्वव्यापिन्नमोऽस्तु ते। भूरियं त्वं जगन्नाथ जलाम्बरहुतासनः वायुर्बुद्धिर्मनश्चापि शर्वरी त्वं नमोऽस्तु ते। धर्मो यज्ञस्तपः सत्यमहिंसा शौचमार्जवं क्षमादानं दया लक्ष्मीर्ब्रह्मचर्यं त्वमीश्वर। त्वं साङ्गाश्चतुरो वेदास्त्वं वेद्यो वेदपारगः। उपवेदा भवानी स सर्वोऽसि त्वं नमोऽस्तु ते। नमो नमस्ते च्युतचक्रपाणे नमोऽस्तु ते माधवमीनमूर्ते। लोके भवान् कारुणिको मतो मे त्रायस्व मां केशवपापबन्धनात्। ममाशुभं नाशय विग्रहस्तं यद्ब्रह्महत्याभिभवं बभूव। दग्धोऽस्मि नष्टोऽस्मि समेक्षकारी पुनीहि तीर्थोऽसि नमो नमस्ते। नमस्ते देवतानाथ नमस्ते गरुडध्वज शङ्खचक्रगदापाणे वासुदेव नमोऽस्तु ते। नमस्ते निर्गुणानन्त अप्रतर्क्याय वेधसे ज्ञानाज्ञाननिरालम्ब सर्वालम्ब नमोऽस्तु ते। रजोयुक्त नमस्तेऽस्तु ब्रह्ममूर्ते सनातन। त्वया सर्वमिदं नाथ जगत्सृष्टं चराचरं। सर्वाधिष्ठितलोकेश विष्णुमूर्ते अधोक्षज। प्रजापाल महाबाहो जनार्दन नमोऽस्तु ते। तमोमूर्ते अहं येष त्वदंस क्रोधसम्भव। गुणाभियुक्तदेवेश सर्वव्यापिन्नमोऽस्तु ते। भूरियं त्वं जगन्नाथ जलाम्बरहुतासनः। वायुर्बुद्धिर्मनश्चापि शर्वरी त्वं नमोऽस्तु ते। धर्मो यज्ञस्तपः सत्य महिंसा शौचमार्जवं। क्षमादानं दया लक्ष्मीर्ब्रह्मचर्यं त्वमीश्वर। त्वं साङ्गाश्चतुरो वेदास्त्वं वेद्यो वेदपारगः। उपवेदा भवानी स सर्वोऽसि त्वं नमोऽस्तु ते। नमो नमस्ते च्युतचक्रपाणे नमोऽस्तु ते माधव मीनमूर्ते। लोके भवान् कारुणिको मतो मे त्रायस्व मां केशव पापबन्धनात्। ममाशुभं नाशय विग्रहस्तं यद्ब्रह्महत्याभिभवं बभूव। दग्धोऽस्मि नष्टोऽस्मि समेक्षकारी पुनीहि तीर्थोऽसि नमो नमस्ते। नमस्ते देवतानाथ नमस्ते गरुडध्वज। शङ्खचक्रगदापाणे वासुदेव नमोऽस्तु ते। नमस्ते निर्गुणानन्त अप्रतर्क्याय वेधसे। ज्ञानाज्ञाननिरालम्ब सर्वालम्ब नमोऽस्तु ते। रजोयुक्त नमस्तेऽस्तु ब्रह्ममूर्ते सनातन। त्वया सर्वमिदं नाथ जगत्सृष्टं चराचरं। सर्वाधिष्ठितलोकेश विष्णुमूर्ते अधोक्षज। प्रजापाल महाबाहो जनार्दन नमोऽस्तु ते। तमोमूर्ते अहं येष त्वदंस क्रोधसम्भव। गुणाभियुक्तदेवेश सर्वव्यापिन्नमोऽस्तु ते। भूरियं त्वं जगन्नाथ जलाम्बरहुतासनः। वायुर्बुद्धिर्मनश्चापि शर्वरी त्वं नमोऽस्तु ते। धर्मो यज्ञस्तपः सत्य महिंसा शौचमार्जवं। क्षमादानं दया लक्ष्मीर्ब्रह्मचर्यं त्वमीश्वर। त्वं साङ्गाश्चतुरो वेदास्त्वं वेद्यो वेदपारगः। उपवेदा भवानी स सर्वोऽसि त्वं नमोऽस्तु ते। नमो नमस्ते च्युतचक्रपाणे नमोऽस्तु ते माधव मीनमूर्ते। लोके भवान् कारुणिको मतो मे त्रायस्व मां केशव पापबन्धनात्। ममाशुभं नाशय विग्रहस्तं यद्ब्रह्महत्याभिभवं बभूव। दग्धोऽस्मि नष्टोऽस्मि समेक्षकारी पुनीहि तीर्थोऽसि नमो नमस्ते। नमस्ते देवतानाथ नमस्ते गरुडध्वज। शङ्खचक्रगदापाणे वासुदेव नमोऽस्तु ते। नमस्ते निर्गुणानन्त अप्रतर्क्याय वेधसे। ज्ञानाज्ञाननिरालम्ब सर्वालम्ब नमोऽस्तु ते। रजोयुक्त नमस्तेऽस्तु ब्रह्ममूर्ते सनातन। त्वया सर्वमिदं नाथ जगत्सृष्टं चराचरं। सर्वाधिष्ठितलोकेश विष्णुमूर्ते अधोक्षज। प्रजापाल महाबाहो जनार्दन नमोऽस्तु ते। तमोमूर्ते अहं येष त्वदंस क्रोधसम्भव। गुणाभियुक्तदेवेश सर्वव्यापिन्नमोऽस्तु ते। भूरियं त्वं जगन्नाथ जलाम्बरहुतासनः। वायुर्बुद्धिर्मनश्चापि शर्वरी त्वं नमोऽस्तु ते। धर्मो यज्ञस्तपः सत्य महिंसा शौचमार्जवं। क्षमादानं दया लक्ष्मीर्ब्रह्मचर्यं त्वमीश्वर। त्वं साङ्गाश्चतुरो वेदास्त्वं वेद्यो वेदपारगः। उपवेदा भवानी स शर्वोऽसि त्वं नमोऽस्तु ते। नमो नमस्ते च्युतचक्रपाणे नमोऽस्तु ते माधव मीनमूर्ते। लोके भवान् कारुणिको मतो मे त्रायस्व मां केशव पापबन्धनात्। ममाशुभं नाशय विग्रहस्तं यद्ब्रह्महत्याभिभवं बभूव। दग्धोऽस्मि नष्टोऽस्मि समेक्षकारी पुनीहि तीर्थोऽसि नमो नमस्ते। नमस्ते देवतानाथ नमस्ते गरुडध्वज शङ्खचक्रगदापाणे वासुदेव नमोऽस्तु ते। नमस्ते निर्गुणानन्त अप्रतर्क्याय वेधसे ज्ञानाज्ञाननिरालम्ब सर्वालम्ब नमोऽस्तु ते। रजोयुक्त नमस्तेस्तु ब्रह्ममूर्ते सनातन त्वया सर्वमिदं नाथ जगत्सृष्टं चराचरं। सर्वाधिष्ठितलोकेश विष्णुमूर्ते अधोक्षज प्रजापाल महाबाहो जनार्दन नमोऽस्तु ते। तमोमूर्ते अहं येष त्वदंस क्रोधसम्भव गुणाभियुक्तदेवेश सर्वव्यापिन्नमोऽस्तु ते। भूरियं त्वं जगन्नाथ जलाम्बर्हुतासनः वायुर्बुद्धिर्मनश्चापि शर्वरी त्वं नमोऽस्तु ते। धर्मो यज्ञस्तपः सत्यमहिंसा शौचमार्जवं क्षमादानं दया लक्ष्मीर्ब्रह्मचर्यं त्वमीश्वर। त्वं साङ्गाश्चतुरो वेदास्त्वं वेद्यो वेदपारगः उपवेदा भवानी स सर्वोऽसि त्वं नमोऽस्तु ते। नमो नमस्ते च्युतचक्रपाणे नमोऽस्तु ते माधव मीनमूर्ते। लोके भवान् कारुणिको मतो मे त्रायस्व मां केशव पापबन्धनात्। ममाशुभं नाशय विग्रहस्तं यद्ब्रह्महत्याभिभवं बभूव। दग्धोऽस्मि नष्टोऽस्मि समेक्षकारी पुनीहि तीर्थोऽसि नमो नमस्ते। नमस्ते देवतानाथ नमस्ते गरुडध्वज शङ्खचक्रगदापाणे वासुदेव नमोऽस्तु ते। नमस्ते निर्गुणानन्त अप्रतर्क्याय वेधसे ज्ञानाज्ञाननिरालम्ब सर्वालम्ब नमोऽस्तु ते। रजोयुक्त नमस्तेस्तु ब्रह्ममूर्ते सनातन त्वया सर्वमिदं नाथ जगत्सृष्टं चराचरं। सर्वाधिष्ठितलोकेश विष्णुमूर्ते अधोक्षज प्रजापाल महाबाहो जनार्दन नमोऽस्तु ते। तमोमूर्ते अहं येष त्वदंस क्रोधसम्भव गुणाभियुक्तदेवेश सर्वव्यापिन्नमोऽस्तु ते। भूरियं त्वं जगन्नाथ जलाम्बर्हुतासनः वायुर्बुद्धिर्मनश्चापि शर्वरी त्वं नमोऽस्तु ते। धर्मो यज्ञस्तपः सत्यमहिंसा शौचमार्जवं क्षमादानं दया लक्ष्मीर्ब्रह्मचर्यं त्वमीश्वर। त्वं साङ्गाश्चतुरो वेदास्त्वं वेद्यो वेदपारगः उपवेदा भवानी स सर्वोऽसि त्वं नमोऽस्तु ते। नमो नमस्ते च्युतचक्रपाणे नमोऽस्तु ते माधव मीनमूर्ते। लोके भवान् कारुणिको मतो मे त्रायस्व मां केशव पापबन्धनात्। ममाशुभं नाशय विग्रहस्तं यद्ब्रह्महत्याभिभवं बभूव। दग्धोऽस्मि नष्टोऽस्मि समेक्षकारी पुनीहि तीर्थोऽसि नमो नमस्ते। नमस्ते देवतानाथ नमस्ते गरुडध्वज शङ्खचक्रगदापाणे वासुदेव नमोऽस्तु ते। नमस्ते निर्गुणानन्त अप्रतर्क्याय वेधसे ज्ञानाज्ञाननिरालम्ब सर्वालम्ब नमोऽस्तु ते। रजोयुक्त नमस्तेस्तु ब्रह्ममूर्ते सनातन त्वया सर्वमिदं नाथ जगत्सृष्टं चराचरं। सर्वाधिष्ठितलोकेश विष्णुमूर्ते अधोक्षज। प्रजापाल महाबाहो जनार्दन नमोऽस्तु ते। तमोमूर्ते अहं येष त्वदंस क्रोधसम्भव। गुणाभियुक्तदेवेश सर्वव्यापिन्नमोऽस्तु ते। भूरियं त्वं जगन्नाथ जलाम्बरहुतासनः। वायुर्बुद्धिर्मनश्चापि शर्वरी त्वं नमोऽस्तु ते। धर्मो यज्ञस्तप सत्य महिंसा शौचमार्जवं। क्षमादानं दया लक्ष्मीर्ब्रह्मचर्यं त्वमीश्वर। त्वं साङ्गाश्चतुरो वेदास्त्वं वेद्यो वेदपारगः। उपवेदा भवानी स सर्वोऽसि त्वं नमोऽस्तु ते। नमो नमस्ते च्युतचक्रपाणे नमोऽस्तु ते माधवमीनमूर्ते। लोके भवान् कारुणिको मतो मे त्रायस्व मां केशवपापबन्धनात्। ममाशुभं नाशय विग्रहस्तं यद्ब्रह्महत्याभिभवं बभूव। दग्धोऽस्मि नष्टोऽस्मि समेक्षकारी पुनीहि तीर्थोऽसि नमो नमस्ते। श्रीवामनपुराणे तृतीयाध्यान्तर्गतं शिवेन कृतं विष्णोस्तोत्रं श्रीविष्णोर्पणमस्तु। ॐ श्रीविष्णवे नमः।